श्रीवटो भैरव ब्रह्म कवचम्। श्रीगणेशाय नमः। श्री उमामहेश्वराभ्यां नमः। श्रीगुरवे नमः। श्रीभैरवाय नमः। श्रीदेव्युवाच भगवन् सर्ववेत्ता त्वं देवानां प्रीतिदायकं भैरवं कवचं ब्रूहि यदि चास्ति कृपामयि। प्राणत्यागं करिष्यामि यदि नो कथयिष्यसि। सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः। इत्थं देव्यावच श्रुत्वा प्रहस्यातिशयं प्रभुः उवाच वचनं तत्र देवदेवो महेश्वरः। ईश्वर उवाच वटुकं कवचं दिव्यं शृणु मत्प्राणवल्लभे चण्डिका तन्त्रसर्वस्वं वटुकस्य विशेषतः। तत्र मन्त्राद्यक्षरं तु वासुदेवस्वरूपकं शङ्खवर्णद्वयो ब्रह्मा वटुकश्चन्द्रशेखरः। आप्तुद्धारणो देवो भैरवः परिकीर्तितः। प्रवक्ष्यामि समासेन चतुर्वर्ग प्रसिद्धये। प्रणवः कामना विद्या लज्जा बीजं च सिद्धिदम्। वटुकायेति विज्ञेयो महापातकनाशनम्। आपदुद्धारणायेति त्वापदुद्धारणं नृणां कुरु त्वयं महेशानि मोहने परिकीर्तितम्। वटुकाय महेशानि स्तम्भने परिकीर्तितम्। लज्जाबीजं तथा विद्यान्मुक्तिदं परिकीर्तितम्। द्वाविंशत्यक्षरो मन्त्रः क्रमेण जगदीश्वरी। ॐ ह्रीं वटुकाय आपदुद्धारणाय कुरु कुरु वटुकाय ह्रीं ॐ इति मन्त्रः सदा जप्य सर्वापद्विनिवृत्तये। कवचस्यास्य मन्त्रस्य ऋषिर्ब्रह्मा प्रकीर्तितः। अनुष्टुप् छन्दसि प्रोक्तं देवता वटुको विभुः। ह्रीं बीजं शक्तिरूपं जहु बीजं कीलकं स्मृतं। शिरो मे पातु वटुको भैरवः परिकीर्तितः। हालं पातु महादेव चक्षुषी पातु चन्द्रमा। कर्णौ मे पातु शङ्करः नासिकां पातु सर्वदा। वक्त्रं पातु महादेवः जिह्वां मे पातु सर्वदा। कण्ठं पातु महेशानः सकन्धौ पातु गणाधिपः। भुजौ पातु महावीर्यः करौ पातु करालयः। हृदयं पातु विश्वात्मा नाभिं पातु गणाधिपः। कटिं पातु जगद्धाता ऊरु मे पातु भैरवः। जानुनी पातु सर्वात्मा। गुल्फौ पातु गणाधिपः। पादौ मे पातु सर्व